ஸ்ரீமத் பாகவத மகாபுராணம் இரண்டாவது ஸ்கந்தம் அத்தியாயம் 4. ஸ்ரீமத் பாகவத மகாபுராணம் செகண்ட் ஸ்கந்தா சாப்டர் 4. படைப்பு பற்றி பரீட்சித்தின் வினா. The process of creation. சூத உவாச்ச வையாசகேரிதி வச்சஸ் தத்வநிச்சயமாத்மனः உபதார்ய மதிம் கிருஷ்ணே ஔதரேய சதீம் व्यधात् आत्मजाया सुताघार पशुद्रविणबन्धुषु राज्ये चाविकले नित्यं विरूढां ममतां जहौ पप्रश्च चेममेवार्थं यन्मां पृच्छत सत्तमाः कृष्णानुभावश्रवणे श्रद्धधानो महामनाः संस्थां विज्ञाय संन्यस्य कर्मत्रैवर्गिकं च यत् वासुदेवे भगवति आत्मभावं दृढं गतः। राजोवाच समीचीनं वचो ब्रह्मन् सर्वज्ञस्य तवानग तमो विशीर्यते मह्यं हरे कथयथ कथाम् भूय एव विवित्सामि भगवान् आत्ममायया यतेधं सृजते विश्वं दुर्विभाव्यम् अधीश्वरैः यथा गोपायति विभुर्यथा संयच्छते पुनः यां यां शक्तिमुपाश्रित्य पुरुषक्तिपरः पुमान् आत्मानं क्रीडयन् क्रीडन् करोति विकरोति च नूनं भगवतो ब्रह्मन् हरेरद्भुतकर्मणः दुर्विभाव्यमिवाभाति कविभिश्चापि चेष्टितं यथा गुणांस्तु प्रकृतेर्युगपत्क्रमसोऽपि वा बिभर्ति भूरिशस्त्वेकः कुर्वन् कर्माणि जन्मभिः विचिकित्सितमेतन्मे ब्रवीतु भगवान्यथा शाब्दे ब्रह्मणि निष्णातः परस्मिंश्च भवान् खलु। सूत उवाच इत्युपामन्त्रितो राज्ञा गुणानुकथने हरेः ऋषिकेशमनुस्मृत्य प्रतिवक्तुं प्रचक्रमे। श्रीशुक उवाच नमः परस्मै पुरुषाय भूयसे सदुद्भवस्थाननिरोधलीलया गृहीतशक्तित्रितयाय देहिनाम् अन्तर्भवायानुपलक्ष्य वर्त्मने। भूयो नमः सद्वृजिनश्चिते सताम् असम्भवायाखिल सत्त्वमूर्तये पुंसां पुनः पारमहंस्य आश्रमे व्यवस्थितानाम् अनुमृग्यतासुषे। नमो नमस्ते वृषभाय सात्वतां विदूरकाष्ठाय मुहुकुयोगिनां निरस्तसाम्यातिशयेन राधसा स्वधामणि ब्रह्मणि रंस्यते नमः। यत्कीर्तनं यत्स्मरणं यदीक्षणं यद्वन्दनं यश्रवणं यदर्हणं लोकस्य सद्यो विदुनोति कल्मषं तस्मै सुभद्रश्रवसे नमो नमः। विचक्षणाय चरणोपसाधनात् सङ्गं युधस्योभयतोऽन्तरात्मनः विन्दन्ति हि ब्रह्मगतिं गदक्लमाः तस्मै सुभद्रश्रवसे नमो नमः। तपस्विनो दानपरा यशस्विनो मनस्विनो मन्त्रविधः सुमङ्गलाः। क्षेमं न विन्दन्ति विना यदर्पणम्। तस्मै सुभद्रश्रवसे नमो नमः। किरातहूनान्ध्रपुलिन्दपुल्कसा आभीरकङ्कायवना कसादयः। येन्ये च पापा यदुपाश्रयाश्रयाः शुध्यन्ति तस्मै प्रभविष्णवे नमः। स एष आत्मात्मवतामधीश्वरः त्रयीमयो धर्ममयस्तपोमयः। कदव्यलीकैरजशङ्करादिभिः वितर्क्यलिङ्गो भगवान् प्रसीदतां। श्रियपतिर्यज्ञपतिः प्रजापतिः धियां पतिर्लोकपतिर्धरापतिः पतिर्गतिश्चान्दकवृष्णिसात्वतां प्रसीदतां मे भगवान् सतां पतिः। यदङ्घ्र्यभिध्यानसमाधिधौतया धियानुपश्यन्ति हि तत्त्वमात्मनः। वदन्ति चैतत् कवयो यथा रुचं स मे मुकुन्दो भगवान् प्रसीदतां। प्रचोदिता येन पुरा सरस्वती वितन्वताजस्य सतीं स्मृतिं हृदि। स्वलक्षणा प्रादुरभूत्किलास्यतः स मे ऋषीणां वृषभ प्रसीदतां। भूतैर्महद्भिर्य इमा पुरो विपुर्निर्माय शेते यदमूषु पूरुषः। भुङ्क्ते गुणान् षोडश षोडशात्मकः शोलङ्कृषीष्ट भगवान् वचांसि मे। नमस्तस्मै भगवते वासुदेवाय वेदसे। पपुर्ज्ञानमयं सौम्य यन्मुखाम्बुरुहासवम्। एतदेवात्मभूराजन् नारदाय विपृच्छते। वेदगर्भोऽभ्यताद् साक्षात् यदाह ஹரிராத்மனஹ. ஸ்ரீமத் பாகவத மகாபுராணம் இரண்டாவது ஸ்கந்தத்தில் நான்காவது அத்தியாயம் சம்பூர்ணம். கோபிகா ஜீவனஸ்மரணம். கோவிந்தா கோவிந்தா நாராயண அகில குரு பகவன் நமஸ்தே.